नमः। ॐ अनन्तगुणगम्भीराय नमः। ॐ श्री सद्गुरुपरब्रह्मणे नमः। ॐ स्वार्थत्यागिने नमः। ॐ श्री सद्गुरुपरब्रह्मणे नमः। ॐ प्रजाप्रियाय नमः। ॐ श्री सद्गुरुपरब्रह्मणे नमः। ॐ तपस्कृतय संसेविने नमः। ॐ श्री सद्गुरुपरब्रह्मणे नमः। ॐ निराडम्बरजीवनाय नमः। ॐ श्री सद्गुरुपरब्रह्मणे नमः। ॐ कर्मयोगिने नमः। ॐ श्री सद्गुरुपरब्रह्मणे नमः। ॐ क्रियामोदिने नमः। ॐ श्री सद्गुरुपरब्रह्मणे नमः। ॐ ध्यानावस्थितमानसाय नमः। ॐ श्री सद्गुरुपरब्रह्मणे नमः। ॐ अहवाश्रमप्रतिष्ठात्रे नमः। ॐ श्री सद्गुरुपरब्रह्मणे नमः। ॐ ग्रन्थये नमः। ॐ श्री सद्गुरुपरब्रह्मणे नमः। ॐ सत्त्वसंस्थिताय नमः। ॐ श्री सद्गुरुपरब्रह्मणे नमः। ॐ जगद्गुरवे नमः। ॐ श्री सद्गुरुपरब्रह्मणे नमः। ॐ जगद्वन्द्याय नमः। ॐ श्री सद्गुरुपरब्रह्मणे नमः। ॐ बहुशिष्यसमन्विताय नमः। ॐ श्री सद्गुरुपरब्रह्मणे नमः। ॐ धर्मप्रियाय नमः। ॐ श्री सद्गुरुपरब्रह्मणे नमः। ॐ धर्मात्मने नमः। ॐ श्री सद्गुरुपरब्रह्मणे नमः। ॐ क्षमावते नमः। ॐ श्री सद्गुरुपरब्रह्मणे नमः। ॐ।